अथ चतुर्विंशोऽध्यायः। मैत्रेय उवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुशालिनीमाह शुक्लाभिव्याहृतं स्मरन्। ऋषिरुवाच माकिदो राजपुत्रीत्थम् आत्मानं प्रत्यनिन्दिते भगवांस्तेऽक्षरो गर्भम् अदूरात् सम्प्रपत्स्यते। धृतव्रतासि भद्रं ते दमेन नियमेन च तपोद्रविणदानैश्च श्रद्धया चेश्वरं भज। सत्त्वयाराधितः शुक्लो वितन्वन्मामकं यशः चेत्ता ते हृदयग्रन्थिम् औदर्यो ब्रह्मभावनः। मैत्रेय उवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूटस्थम् अभजद्गुरुम्। तस्यां बहुतिते काले भगवान् मधुसूदनः कार्दमं वीर्यमापन्नो जज्ञे अग्निरिव दारुणी। अवादयंस्तदा व्योम्नि वादित्राणि घनागनाः गायन्ति तं स्म गन्धर्वा नृत्यन्ति अप्सरसो मुदा। पेतुः सुमनसो दिव्याः खेचरैरपवर्जिताः प्रसेदुश्च दिशः सर्वा अंभांसि च मनांसि च। तत्कर्दमाश्रमपदं सरस्वत्या परिश्रुतं स्वयंभूः साकं ऋषिभिः मरीच्यादिभिरभ्ययात्। भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुहन् तत्त्वसङ्ख्यानविज्ञप्त्यै जातं विद्वान् अजस्वराट्। सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितम् प्रहृष्यमाणैरसुभिः कर्दमं चेदमभ्यदात्। ब्रह्मोवाच त्वया मेऽपचितिस्तात कल्पिता निर्व्यलीकतः यन्मे सञ्जगृहे वाक्यम् भवान् मानदमानयन्। एतावत्येव शुश्रूषा कार्यापितरिपुत्रकैः भाडम् इत्यनुमन्येत गौरवेण गुरोर्वचः। इमा दुहितरः सभ्य तव वत्स सुमध्यमाः सर्गमेतं प्रभावैः स्वैः बृंहयिष्यन्त्यनेकधा। अतस्त्वं ऋषिमुख्येभ्यो यथाशीलं यथा रुचि आत्मजाः परिदेह्यद्य विस्तृणीः यशो भुवि। वेदाहमाद्यं पुरुषम् अवतीर्णं स्वमायया भूतानां शेवधिं देहम् बिभ्राणं कपिलं मुने। ज्ञानविज्ञानयोगेन कर्मणामुद्धरन् जटाः हिरण्यकेशः पद्माक्षः पद्ममुद्रा पदाम्बुजः। एष मानविते गर्भं प्रविष्टः कैटभार्दनः अविद्यासंशयग्रन्थिं चित्वा गां विचरिष्यति। अयं सिद्धगणाधीशः साङ्ख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यां गन्ता ते कीर्तिवर्धनः। मैत्रेय उवाच तावाश्वास्य जगत्स्रष्टा कुमारैः सह नारदः हंसोऽहंसेन यानेन त्रिधाम परमं ययौ। गते शतधृतौ क्षत्तः कर्दमस्तेन चोदितः यतोदितं स्वदुहितृः प्रादात् विश्वसृजां ततः। मरीचये कलां प्रादात् अनसूयां मतात्रये श्रद्धाम् अङ्गिरसे यच्छत् पुलस्त्याय हविर्भुवम्। पुलहाय गतिं युक्तां क्रतवे च क्रियां सतीं ख्यातिं च भृगवे यच्छत् वसिष्ठायाप्यरुन्धतीम्। अतर्वणे ददात् शान्तिं यया यज्ञो वितन्यते विप्रर्षभान् कृतोद्वाहान् सदारान् समलालयत्। ततस्तर्षयः क्षत्तः कृतदारा निमन्त्र्यतम् प्रातिष्ठन्नन्दिमापन्नाः स्वं स्वम् आश्रममण्डलम्। स चावतीर्णं त्रियुगम् आज्ञाय विबुधर्षभम् विविक्त उपसङ्गम्य प्रणम्य समभाषत। अहो पापच्यमानानां निरये स्वैरमङ्गलैः कालेन भूयसा नूनम् प्रसीदन्तीह देवताः। बहुजन्म विपक्वेन सम्यग् योग समाधिना
द्रष्टुं यतन्ते यतयः शून्यागारेषु यत्पदम् स एव भगवानद्य हेलनं न गणय्यनः गृहेषु जातो ग्राम्याणां यस्वानां पक्षपोषणः स्वीयं वाक्यमृतं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुः भगवान् ज्ञानं भक्तानां मानवर्धनः तान्येव तेभिरूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानाम् अरूपिणः त्वां सूरिभिः तत्त्वबुभुत्सयाद्धा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशोवबोध वीर्यश्रिया पूर्तमहं प्रपद्ये परं प्रदानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये आस्माभिपृच्छेद्य पतिं प्रजानां त्वयावतीर्णार्न उताप्तकामः परिव्रजत्पदवीम् आस्थितोऽहम् चरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथाजनि मया तुभ्यं यदवोचमृतं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मतायात्मदर्शने एष आत्मपथोऽव्यक्तो नष्टः कालेन भूयसा तं प्रवर्तयितुं देहम् इमं विद्धि मया वृतं गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणां जित्वा सुदुर्जयं मृत्युम् अमृतत्वाय मां भज मामात्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोको अभयमृच्छसि मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चातितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः व्रतं सास्थितो मौनम् आत्मैकशरणो मुनिः निस्सङ्गो व्यचरत् क्षोणीम् अनग्निः अनिकेतनः मनो ब्रह्मणि युञ्जानो यत्तत् सदसतः परम् गुणावभासे विगुण एकभक्त्यानुभाविते निरहङ्कृतिः निर्ममश्च निर्द्वन्द्वः समदृक् स्वदृक् प्रत्यक् प्रशान्तधीर्धीरः प्रशान्तोर्मिरिवोदधिः वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि चात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 24 श्रीहरये नमः। अथ 25 शौनक उवाच कपिलः तत्त्वसङ्ख्याता भगवान् आत्ममायया जातः स्वयमजः साक्षात् आत्मप्रज्ञप्तये नृणाम् न ह्यस्य वर्ष्मणः पुंसाम् वरिण्णः सर्वयोगिनाम् विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः यद्यद्विधत्ते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्ददानस्य कीर्तन्यानि अनुकीर्तय। सूत उवाच द्वैपायनसकस्त्वेवं मैत्रेयो भगवांस्तथा प्राहेदं विदुरं प्रीत आन्वीक्षिक्यां प्रचोदितः। मैत्रेय उवाच पितरिप्रस्थितेरण्यं मातुः प्रियचिकीर्षया तस्मिन् बिन्दुसरेवात्सीत् भगवान् कपिलः किल तमासीनम् अकर्माणम्
तत्त्वमार्गाग्रदर्शनम् स्वसुतं देवहूत्याः दातुः संस्मरति वचः देवहूतिरुवाच निर्विण्णा नितरां भूमन् असदिन्द्रियतर्षणात् येन सम्भाव्यमानेन प्रपन्नान्दं तमः प्रभो तस्य त्वं तमसोऽन्धस्य दुष्पारस्याद्य पारगम् सच्चक्षुः जन्मनामन्ते लब्धं मे त्वदनुग्रहात् याद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुः सूर्य इवोदितः अथ मे देव सम्मोहम् अपाक्रष्टुं त्वमर्हसि योऽवग्रहोऽहम् ममेतीत्येतस्मिन् योजितस्त्वया तं त्वागताहं शरणं शरण्यं स्वभृत्य संसारतरोः कुठारम् जिज्ञासयाहं प्रकृतेः पूरुषस्य नमामि सद्धर्मविदां वरिष्ठम् मैत्रेय उवाच इति स्वमातुः निरवद्यमीप्सितम् निशम्य पुंसाम् अपवर्गवर्धनम् दियाभिनन्द्यात्मवतां सतां गतिः भवाश ईशत् स्मितशोभिताननः श्रीभगवानुवाच योगाध्यात्मिकः पुंसाम् मतो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोचं पुरानघे ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुणम् चेतः कल्वस्य बन्धाय मुक्तये चात्मनो मतम् गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानोत्तैः कामलोभादिभिर्मलैः वीतं यदा मनः शुद्धम् अदुःखम् असुखं समम् तदा पुरुषात्मानं केवलं प्रकृतेः परं निरन्तरं स्वयं ज्योतिः अणिमानम् अखण्डितम् ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत्युदासीनं प्रकृतिं च हतौजसम् न युज्यमानया भक्त्या भगवती अखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गम् अजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारम् अपावृतम् तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढाम् मत्कृते त्यक्तकर्माणः त्यक्तस्वजनबान्धवाः मदाश्रयाः कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापा नैतान् मद्गतचेतसः त एते साधवः साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वथते प्रार्थ्यः सङ्गदोषहराहिते सतां प्रसङ्गान् मम वीर्यसंविदो भवन्ति हृत्कर्णरसायनाः कथाः तज्जोषणाद् आश्वपवर्गवर्त्मनि श्रद्धारतिः भक्तिरनुक्रमिष्यति भक्त्या पुमान् जातविराग ऐन्द्रियात् दृष्टश्रुतान्मद्रचनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यतिष्यते ऋजुभिः योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मयि अर्पितया च भक्त्या मां प्रत्यगात्मानम् इहावरुन्धे देवहूतिरुवाच काचित् त्वय्युचिता भक्तिः कीदृशी मम गोचरा यया पदं ते निर्वाणम् अञ्जसान्वाष्णवाहम् यो योगो भगवद्बाणो निर्वाणात्मन्स्त्वयोदितः कीदृशः कति चाङ्गानि यतः तत्त्वावबोधनम् तदेतन्मे विजानीहि यताहं मन्दधीर्हरे सुखं बुद्ध्येय दुर्बोधम्
योषा भवदनुग्रहात् मैत्रेय उवाच विदित्वार्तं कपिलो मातुरित्थं जातस्नेहो यत्र तन्वाभिजातः तत्त्वाम्नायं यत्प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिवितानयोगं श्रीभगवानुवाच देवानां गुणलिङ्गानाम् आनुष्यदिककर्मणां सत्त्वयेवैकमनसो वृत्तिः स्वाभाविकी तु या अनिमित्ता भागवती भक्तिः सिद्धेर्गरीयसी जरयत्याशु या कोशं निगीर्णम् अनलो यता नैकात्मतां मे स्पृहयन्ति केचिन् मत्पादसेवाभिरता मदीहाः येऽन्योन्यतो भागवताः प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराण्यम्बसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि साकं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैरुदार विलास हासेक्षितवामसूक्तैः हृतात्मनो हृतप्राणांश्च भक्तिः अनिच्छतो मे गतिमण्वीं प्रयुङ्क्ते अतो विभूतिं मम मायाविनस्ताम् ऐश्वर्यम् अष्टाङ्गम् अनुप्रवृत्तम् श्रियं भागवतीं वा स्पृहयन्ति भद्राम् परस्य मे तेष्णुवते तु लोके न कर्हि चिन्मत्पराः शान्तरूपे नङ्क्ष्यन्ति नो मे निमिषो लेडिहेतिः येषामहं प्रिय आत्मा सुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामुम् आत्मानम् उभयायिनम् आत्मानम् अनुयेचेह ये रायः पशवो गृहाः विसृज्य सर्वान् अन्यांश्च मामेवं विश्वतोमुखम् भजन्ति अनन्यया भक्त्या तान् मृत्योरतिपारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वातिवातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निः मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्ति अकुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पञ्चविंशोऽध्यायः श्रीहरये नमः। श्रीहरये नमः। अथ षड्विंशोऽध्यायः श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितम् स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगताम् अभ्यपद्यत लीलया गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः सैह ज्ञानगूहया एवं पराभिज्ञानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतम् भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम् देवहूतिरुवाच
प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। श्रीभगवानुवाच यत्तत् त्रिगुणमव्यक्तम् नित्यम् सदसदात्मकम् प्रधानम् प्रकृतिम् प्राहुः अविशेषम् विशेषवत्। पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिः दशभिस्तथा एतत् चतुर्विंशतिकम् गणम् प्राधानिकम् विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रम् त्वग्दृग्रसननासिकाः वाक्करौ चरणौ मेढ्रम् पायुर्दशम उच्यते। मनो बुद्धिरहङ्कारः चित्तम् इत्यन्तरात्मकम् चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्यः सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः। प्रभावम् पौरुषम् प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तःपुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानाम् भगवान् आत्ममायया। दैवात् क्षुभितधर्मिण्याम् स्वस्याम् योनौ परः पुमान् आधत्त वीर्यम् सासूत महत्तत्त्वम् हिरण्मयम्। विश्वम् आत्मगतम् व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रम् आत्मप्रस्वापनम् तमः। यत्तत् सत्त्वगुणम् स्वच्छम् शान्तम् भगवतः पदम् यदाहुः वासुदेवाख्यम् चित्तम् तन्महदात्मकम्। स्वच्छत्वम् अविकारित्वम् शान्तत्वम् इति चेतसः वृत्तिभिः लक्षणम् प्रोक्तम् यथापाम् प्रकृतिः परा। महत्तत्त्वाद्विकुर्वाणात् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यत। वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणाम् च भूतानाम् महतामपि। सहस्रशिरसं साक्षात् यम् अनन्तम् प्रचक्षते सङ्कर्षणाख्यम् पुरुषम् भूतेन्द्रियमनोमयम्। कर्तृत्वम् करणत्वम् च कार्यत्वम् चेति लक्षणम् शान्तघोरविमूढत्वम् इति वा स्यादहङ्कृतेः। वैकारिकाद्विकुर्वाणात् मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्याम् वर्तते कामसम्भवः। यद्विदुः ह्यनिरुद्धाख्यम् ऋषिकाणाम् अधीश्वरम् शारदेन्दीवरश्यामम् सम्राज्ञम् योगिभिः शनैः। तैजसात्तु विकुर्वाणात् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणाम् अनुग्रहः। संशयोत विपर्यासो निश्चयः स्मृतिरेव च स्वाप इत्युच्यते बुद्धेः लक्षणम् वृत्तितः पृथक्। तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेर्विज्ञानशक्तिता। तामसाच्च विकुर्वाणात् भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत् तस्मात् नभः श्रोत्रम् तु शब्दगम्। अर्थाश्रयत्वम् शब्दस्य द्रष्टुः लिङ्गत्वमेव च तन्मात्रत्वम् च नभसो लक्षणम् कवयो विदुः। भूतानाम् छिद्रदातृत्वम् बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वम् नभसो वृत्तिलक्षणम्। नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुः त्वक्स्पर्शस्य च सङ्ग्रहः। मृदुत्वम् कठिनत्वम् च शैत्यम् उष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वम् तन्मात्रत्वम् नभस्वतः।
चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणम् वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरितादभूत् समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनम् द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रिडेव च रूपमात्राद्विकुर्वाणात् तेजसो दैवचोदितात् रसमात्रम् अभूत्तस्मात् अम्भो जिह्वारसग्रहः कषायो मधुरस्तिक्तः कट्वं लयिति नैकधा भौतिकानां विकारेण रस एको विविद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः रसमात्राद्विकुर्वाणात् अम्भसो दैवचोदितात् गन्धमात्रम् अभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भपूतिसौरभ्य शान्तोग्राम्लादिभिः पृथक् द्रव्यावयववैषम्यात् गन्ध एको विविद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणम् नभो गुणविशेषोऽर्थो यस्य तत् श्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत् स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तत् चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद् रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते परस्य दृश्यते धर्मो हि अपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमौ एवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्तमै कालकर्मगुणोपेतो जगदादिरुपाविशत् ततस्तेनानुविद्धेभ्यो युक्तेभ्योऽण्डम् अचेतनम् उत्थितं पुरुषो यस्माद् उदतिष्ठद् असौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयाद् अण्डकोशात् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्बिभेदकम् निरभिद्यतास्य प्रथमम् मुखं वाणी ततोऽभवत् वाण्या वह्निरतो नासे प्राणोतो घ्राणयेतयोः घ्राणाद्वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येताम् कर्णौ श्रोत्रं ततो दिशः निर्बिभेद विराजस्त्वक् रोमश्मश्वादयस्ततः ततवोषधयश्चासन् शिश्नं निर्बिबिदे ततः रेतस्तस्मात् आप आसन् निरभिद्यत वै गुदम् गुदाद् अपानोपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येताम् बलं ताभ्याम् ततस्वराट् पादौ च निरभिद्येताम् गतिस्ताभ्याम् ततो हरिः नाड्योऽस्य निरभिद्यन्त ताभ्यो लोहितम् आभृतम् नद्यस्ततः समभवन् उदरं निरभिद्यत क्षुत्पिपासे ततस्याताम् समुद्रस्त्वेतयोरभूत् अथास्य हृदयं भिन्नम् हृदयान्मन उत्थितम् मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रः चित्तं चैत्यस्ततोऽभवत् एते ह्यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुः खानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुः नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो
नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्नमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षुत्रिभ्याम् उदरं सिन्धुः नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलात् उदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोदियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षड्विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। अथ सप्तविंशोऽध्यायः। श्रीभगवानुवाच प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः अविकाराद् अकर्तृत्वात् निर्गुणत्वात् जलार्कवत् स एष यर्हि प्रकृतेः गुणेषु अभिविषज्यते अहङ्क्रिया विमूढात्मा कर्तास्मीत्यभिमन्यते तेन संसारपदवीम् अवशोऽभ्येत्य निर्वृतः प्रासङ्गिकैः कर्मदोषैः सदसन्मिश्रयोनिषु अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्ने अनर्थागमो यथा अत एव शनैश्चित्तम् प्रसक्तम् असताम् पथि भक्तियोगेन तीव्रेण विरक्त्या च नयेद्वशम् यमादिभिर्योगपतैः अभ्यसन् श्रद्धयान्वितः मयि भावेन सत्येन मत्कथाश्रवणेन च सर्वभूतसमत्वेन निर्वैरेण प्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलीयसा यदृच्छयोपलब्धेन सन्तुष्टो मितभुङ्मुनिः विविक्तशरणः शान्तो मैत्रः करुणात्मवान् सानुबन्धे च देहेऽस्मिन् अकुर्वन् असदाग्रहम् ज्ञानेन दृष्टतत्त्वेन प्रकृतेः पुरुषस्य च निवृत्तबुद्ध्यवस्थानो दूरीभूतान्यदर्शनः उपलभ्यात्मनात्मानं चक्षुषेवार्कम् आत्मदृक् मुक्तलिङ्गं सदाभासम् असति प्रतिपद्यते सतो बन्धुम् असच्चक्षुः सर्वानुस्यूतम् अद्वयम् यथा जलस्थ आभासः स्थलस्तेनावदृश्यते स्वाभासेन तथा सूर्यो जलस्तेन दिवि स्थितः एवं त्रिवृदहङ्कारो भूतेन्द्रियमनोमयैः स्वाभासैः लक्षितोनेन सदाभासेन सत्यदृक् भूतसूक्ष्मेन्द्रियमनो बुद्ध्यादिष्विह निद्रया लीनेषु असति यस्तत्र विनिद्रो निरहङ्क्रियः मन्यमानस्तदात्मानम् अनष्टो नष्टवन्मृषा नष्टेऽहङ्करणे द्रष्टा नष्टवित्त इवातुरः एवं प्रत्यवमृष्यासौ आत्मानं प्रतिपद्यते साहङ्कारस्य द्रव्यस्य योऽवस्थानम् अनुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिर्ब्रह्मन् न विमुञ्चति कर्हिचित् अन्योन्यापाश्रयत्वाच्च नित्यत्वादनयोः प्रभो
यथा गन्धस्य भूमेश्च न भावो व्यतिरेकतः अपां रसस्य च यथा तथा बुद्धेः परस्य च अकर्तुः कर्मबन्धोऽयम् पुरुषस्य यदाश्रयः गुणेषु सत्सु प्रकृतेः कैवल्यम् तेष्वतः कथम् क्वचित्तत्त्वावमर्शेन निवृत्तम् भयमुल्बणम् अनिवृत्तनिमित्तत्वात् पुनः प्रत्यवतिष्ठते। श्रीभगवानुवाच अनिमित्तनिमित्तेन स्वधर्मेणामलात्मना तीव्रया मयि भक्त्या च श्रुतसंहृतया चिरम् ज्ञानेन दृष्टतत्त्वेन वैराग्येण बलीयसा तपोयुक्तेन योगेन तीव्रेण आत्मसमाधिना प्रकृतिः पुरुषस्येह दह्यमानात्वहर्निशम् तिरोभवित्री शनकैः अग्नेर्योनिरिवारणिः भुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभम् दत्ते स्वे महिम् निस्थितस्य च यता हि अप्रतिबुद्धस्य प्रस्वापो बह्वनर्थभृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते। एवं विदिततत्त्वस्य प्रकृतिः मयि मानसम् युञ्जतो नापकुरुत आत्मा रामस्य कर्हिचित् यदैवम् अध्यात्मरतः कालेन बहुजन्मना सर्वत्र जात वैराग्य आब्रह्मभुवनान् मुनिः मद्भक्तः प्रतिबुद्धार्तो मत्प्रसादेन भूयसा निःश्रेयसम् स्वसंस्थानम् कैवल्याख्यम् मदाश्रयम् प्राप्नोतीहाञ्जसा धीरः स्वदृशाच्छिन्न संशयः यद्गत्वा न निवर्तेत योगी लिङ्गाद्विनिर्गमे यदा न योगोपचितासु चेतो मायासु सिद्धस्य विसज्जतेऽङ्ग अनन्यहेतुष्वथमे गतिः स्यात् आत्यन्तिकी यत्र न मृत्युहासः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 27. श्रीहरये नमः। श्रीहरये नमः। श्रीहरये। अथाष्टाविंशोऽध्यायः। श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् स्वधर्माचरणं शक्त्या विधर्माच्च निवर्तनम् दैवाल्लब्धेन सन्तोष आत्मवित् चरणार्चनम् ग्राम्यधर्मनिवृत्तिश्च मोक्षधर्मरतिस्तथा मितमेद्यादनं शश्वत विविक्तक्षेमसेवनम् अहिंसा सत्यमस्तेयम् यावद् अर्थपरिग्रहः ब्रह्मचर्यम् तपःशौचम् स्वाध्यायः पुरुषार्चनम् मौनम् सदासनजय स्थैर्यम् प्राणजयः शनैः प्रत्याहारश्चेन्द्रियाणाम् विषयान् मनसा हृदि स्वधिष्ण्यानाम् एकदेशे मनसा प्राणधारणम् वैकुण्ठलीलाभिज्ञानम् समादानम् तथात्मनः एतैरन्यैश्च पतिभिः मनो दुष्टमसत्पथम् बुद्ध्या युञ्जीतशनकैः जितप्राणो ह्यतन्द्रितः शुचौ देशे प्रतिष्ठाप्य विजितासन आसनम् तस्मिन् स्वस्ति समासीन ऋजुकायः समभ्यसेत् प्राणस्य शोधयेन्मार्गम् पूरकुम्भकरेचकैः प्रतिकूलेन वा चित्तम् यथा स्थिरम् अचञ्चलम् मनोचिरात् स्याद्विरजम् जितश्वासस्य योगिनः वायुवग्निभ्याम् यथा लोहम् ध्मातम् त्यजति वैमलम् प्राणायामैर्दहेद्दोषान् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेन अनीश्वरान् गुणान् यदा मनस्त्वम् विरजम् योगेन सुसमाहितम् काष्ठाम् भगवतो ध्यायेत्
स्वनासाग्रावलोकनः प्रसन्नवदनाम्बोजम् पद्मगर्भारुणेक्षणम् नीलोत्पलदलश्यामम् शङ्खचक्रगदाधरम् लसत्पङ्कजकिञ्जल्क पीतकौशेयवाससम् श्रीवत्सवक्षसम् भ्राजत्कौस्तुभामुक्तकन्धरम् मत्तद्विरेपकलया परीतम् वनमालया परार्ध्यहारवलय किरीटाङ्गदनूपुरम् काञ्चीगुणोल्लसच्छ्रोणिम् हृदयाम्भोजविष्टरम् दर्शनीयतमम् शान्तम् मनोनयनवर्धनम् अपीच्य दर्शनम् शश्वत् सर्वलोकनमस्कृतम् सन्तम् वयसि कैशोरे भृत्यानुग्रहकातरम् कीर्तन्यतीर्थयशसम् पुण्यश्लोकयशस्करम् ध्यायेद्देवम् समग्राङ्गम् यावन्नच्यवते मनः स्थितम् व्रजन्तम् आसीनम् शयानम् वा गुहाशयम् प्रेक्षणीये हितम् ध्यायेत् शुद्धभावेन चेतसा तस्मिन् लब्धपदम् चित्तम् सर्वावयवसंस्थितम् विलक्ष्यैकत्र संयुज्यात् अङ्गे भगवतो मुनिः सञ्चिन्तयेद्भगवतश्चरणारविन्दम् वज्राङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रवाल ज्योत्स्नाभिराहतमहद्हृदयान्धकारम् यच्छौचनिःसृतसरित्प्रवरोदकेन तीर्थेन मूर्ध्न्यधिकृतेन शिवः शिवोऽभूत् ध्यातुर्मनः शमनशैलनिसृष्टवज्रम् ध्यायेच्चिरम् भगवतः चरणारविन्दम् जानुद्वयम् जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः ऊर्वोर्निधाय करपल्लवरोचिषा यत् संलालितम् हृदि विभोरभवस्य कुर्यात् ऊरू सुपर्ण्यभुजयोः अधिशोभमानौ ओजोनिधि अतसिका कुसुमावभासौ व्यालम् विपीतवरवाससि वर्तमान काञ्चीकलापपरिरम्भि नितम्बबिम्बम् नाभिह्रदम् भुवनकोशगुहोदरस्थम् यत्रात्मयोनिदिशणाखिललोकपद्मम् व्यूढम् हरिन्मणिवृषस्तनयोरमुष्य ध्यायेद्वयम् विशदहारमयूकगौरम् वक्षोदिवासम् ऋषभस्य महाविभूतेः पुंसाम् मनोनयन निर्वृतिम् आदधानम् कण्ठम् च कौस्तुभमणेः अधिभूषणार्थम् कुर्यान्मनसि अखिललोकनमस्कृतस्य बाहुंश मन्दरगिरेः परिवर्तनेन निर्निक्तबाहुवलयानधिलोकपालान् सञ्चिन्तयेत् दशशतारम् असह्यतेजः शङ्कम् च तत्करसरोरुह राजहंसम् कौमोदकीम् भगवतो दयिताम् स्मरेत दिग्दामरादि भटशोणितकर्दमेन मालाम् मधुव्रतवरूथ गिरोपगुष्टाम् चैत्यस्य तत्त्वममलम् मणिमस्य कण्ठे भृत्यानुकम्पितधियेह गृहीतमूर्तेः सञ्चिन्तयेत् भगवतो वदनारविन्दम् यद्विस्फुरन्मकरकुण्डलवल्गितेन विद्योतितामलकपोलम् उदारनासम् यच्छ्रीनिकेतमलिभिः परिसेव्यमानम् भूत्या स्वया कुटिलकुन्तलवृन्दजुष्टम् मीनद्वयाश्रयम् अधिक्षिपदब्जनेत्रम् ध्यायेन्मनोमयम् अतन्द्रित उल्लसद्भ्रूः तस्यावलोकमधिकम् कृपयाति घोर तापत्रयोपशमनाय
निसृष्टमक्ष्णोः स्निग्धस्मितानुगुणितं विपुलप्रसादम् ध्यायेच्चिरं विपुलभावनया गुहायाम् हासं हरेः अवनताखिललोकतीव्र शोकाश्रुसागरविशोषणम् अत्युदारम् सम्मोहनाय रचितम् निजमाययास्य भ्रूमण्डलम् मुनिकृते मकरध्वजस्य ध्यानायनम् प्रहसितम् बहुलाधरोष्ट भासारुणायित तनुद्विजकुन्दपङ्क्ति ध्यायेत् स्वदेहकुहरे अवसितस्य विष्णोः भक्त्यार्द्रयार्पितमना न पृथक् दिदृक्षेत् एवं हरौ भगवति प्रतिलब्धभावो भक्त्या द्रवद्हृदय उत्पुलकः प्रमोदात् औत्कण्ठ्यबाष्पकलया मुहुरर्द्यमानः तच्चापि चित्तबडिशम् शनकैर्वियुङ्क्ते मुक्ताश्रयम् यर्हि निर्विषयम् विरक्तम् निर्वाणम् मृच्छति मनः सहसा यथार्चिः आत्मानमत्र पुरुषो व्यवधानमेकम् अन्वीक्षते प्रतिनिवृत्तगुणप्रवाहः सोऽप्येतया चरमया मनसो निवृत्त्या तस्मिन्महिम्न्यवसितः सुखदुःखबाह्ये हेतुत्वम् अप्यसति कर्तरि दुःखयोर्यत् स्वात्मन् विधत्त उपलब्धपरात्मकाष्ठः देहं च तं न चरमः स्थितमुत्थितं वा सिद्धो विपश्यति यतोऽध्यगमत्स्वरूपम् दैवादुपेतम् अथ दैववशादपेतम् वासो यथा परिकृतम् मदिरामदान्दः देहोऽपि दैववशगः खलु कर्म यावत् स्वारम्भकम् प्रतिसमीक्षत एव सासुः तम् सप्रपञ्चम् अधिरूढसमाधियोगः स्वाप्नम् पुनर्न भजते प्रतिबुद्धवस्तुः यथा पुत्राच्च वित्ताच्च पृथङ्मर्त्यः प्रतीयते अप्यात्मत्वेनाभिमतात् देहादेहे पुरुषस्तथा यतोल्मुखाद् विस्फुलिङ्गात् धूमाद्वापि स्वसम्भवात् अप्यात्मत्वेनाभिमतात् यथाग्निः पृथगुल्मुखात् भूतेन्द्रियान्तःकरणात् प्रधानाज्जीवसंहितात् आत्मा तथा पृथग्द्रष्टा भगवान् ब्रह्मसंहितः सर्वभूतेषु चात्मानम् सर्वभूतानि चात्मनि ईक्षेत अनन्यभावेन भूतेष्विव तदात्मताम् स्वयोनिषु यथा ज्योतिः एकम् नाना प्रतीयते योनीनाम् गुणवैषम्यात् तथात्मा प्रकृतौ स्थितः तस्मादिमाम् स्वाम् प्रकृतिम् दैवीम् सदसदात्मिकाम् दुर्विभाव्याम् पराभाव्य स्वरूपेणावतिष्ठते इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 28 श्रीहरये नमः। श्रीहरये नमः। श्रीहरये। अथैकोनत्रिंशोऽध्यायः। देवहूतिरुवाच लक्षणम् महदादीनाम् प्रकृतेः पुरुषस्य च स्वरूपम् लक्ष्यते मीशाम् येन तत्पारमार्थिकम् यथा साङ्ख्येषु कथितम् यन्मूलम् तत्प्रचक्षते भक्तियोगस्य मे मार्गम् ब्रूहि विस्तरशः प्रभो विरागो येन पुरुषो भगवन् सर्वतो भवेत् आचक्ष्वजीवलोकस्य विविधा मम संसृतिः कालस्येश्वररूपस्य परेषाम् च परस्य ते स्वरूपम् बत कुर्वन्ति यद्धेतोः कुशलम् जनाः लोकस्य मिथ्याभिमतेरचक्षुषः चिरम् प्रसुप्तस्य तमस्य नाश्रये
शान्तस्य कर्मसु अनुविद्धया धिया त्वमाविरासीः किल योगभास्करः। मैत्रेय उवाच इति मातुर्वचः श्लक्ष्णम् प्रतिनन्द्य महामुनिः आभभाषे कुरुश्रेष्ठ प्रीतस्ताम् करुणार्दितः। श्रीभगवानुवाच भक्तियोगो बहुविधो मार्गैः भामिनि भाव्यते स्वभावगुणमार्गेण पुंसाम् भावो विभिद्यते। अभिसन्धाय यो हिंसाम् दम्भम् मात्सर्यमेव वा संरम्भी भिन्नदृग्भावम् मयि कुर्यात् स तामसः। विषयान् अभिसन्धाय यश ऐश्वर्यमेव वा अर्चादौ अर्चयेद्यो माम् पृथग्भावः स राजसः। कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणम् यजेत् यष्टव्यमिति वा पृथग्भावः स सात्विकः। मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिः अविच्छिन्ना यथा गङ्गाम्बसोऽम्बुदौ। लक्षणम् भक्तियोगस्य निर्गुणस्य ह्युदाहृतम् अहैतुक्यव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्य सार्ष्टि सामीप्य सारूप्यैकत्वमप्युत दीयमानम् न गृह्णन्ति विना मत्सेवनम् जनाः। स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येनातिव्रज्य त्रिगुणम् मद्भावायोपपद्यते। निषेवितेनानिमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्तेन नातिहिंस्रेण नित्यशः। मद्दिष्ण्यदर्शनस्पर्श पूजास्तुत्यभिवन्दनैः भूतेषु मद्भावनया सत्त्वेन सङ्गमेन च महताम् बहुमानेन दीनानाम् अनुकम्पया मैत्र्या चैवात्मतुल्येषु यमेन नियमेन च आध्यात्मिकानुश्रवणात् नाम सङ्कीर्तनाच्च मे आर्जवेन आर्यसङ्गेन निरहम् क्रियया तथा मद्दर्मणो गुणैरेतैः परिसंशुद्ध आशयः पुरुषस्याञ्जसाभ्येति श्रुतमात्र गुणम् हि माम् यथा वातरथो घ्राणम् आवृङ्क्ते गन्धाशयात्। एवम् योगरतम् चेत आत्मानम् अविकार्यत् अहम् सर्वेषु भूतेषु भूतात्मावस्थितः सदा तमवज्ञाय माम् मर्त्यः कुरुते अर्चाविडम्बनम् यो माम् सर्वेषु भूतेषु सन्तम् आत्मानमीश्वरम् हित्वार्चाम् भजते मौढ्यात् भस्मन्येव जुहोति सः। द्विषतः परकाये माम् मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमृच्छति। अहम् उच्चावचैर्द्रव्यैः क्रिययोत्पन्नया नगे नैव तुष्ये अर्चितोऽर्चायाम् भूतग्रामावमानिनः। अर्चादौ अर्चयेत्तावत् ईश्वरम् माम् स्वकर्मकृत् यावन्न वेद स्वहृदि सर्वभूतेषु अवस्थितम् आत्मनश्च परस्यापि यः करोति अन्तरोदरम् तस्य भिन्नदृशो मृत्युः विदधे भयमुल्बणम्। अथ माम् सर्वभूतेषु भूतात्मानम् कृतालयम् अर्हयेत् दानमानाभ्याम् मैत्र्या भिन्नेन चक्षुषा। जीवा श्रेष्ठा ह्यजीवानाम् ततः प्राणभृतः शुभे ततः सचित्ताः प्रवराः ततश्च इन्द्रियवृत्तयः तत्रापि स्पर्शवेदिभ्यः प्रवरारसवेदिनः तेभ्यो गन्धविदः श्रेष्ठाः ततः शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयतो दतः तेषाम् बहुपदा श्रेष्ठाः चतुष्पादस्ततो द्विपाद ततो वर्णाश्च चत्वारः तेषाम् ब्राह्मण उत्तमः। ब्राह्मणेष्वपि वेदज्ञो ह्यर्थज्ञो अभ्यधिकस्ततः अर्थज्ञात् संशयच्चेत्ता
ततः श्रेयान् स्वकर्मकृत् मुक्तसङ्गस्ततो भूयान् अदोग्धा धर्ममात्मनः तस्मान्मय्यर्पिताशेष क्रियार्तात्मा निरन्तरः मय्यर्पितात्मनः पुंसो मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनसैतानि भूतानि प्रणमेद्बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगश्च योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् एतत् भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानं पुरुषं दैवं कर्म विचेष्टितं रूपभेदास्पदं दिव्यं काल इत्यभिधीयते भूतानां महदादीनां यतो भिन्नदृशां भयं योऽन्तः प्रविश्य भूतानि भूतैरत्यखिलाश्रयः स विष्णुवाक्यो अधियज्ञोऽसौ कालः कलयतां प्रभुः न चास्य कश्चिद्दयितो न द्वेष्यो न च बान्धवः आविशति अप्रमत्तोऽसौ प्रमत्तं जनमन्तकृत् यद्भयाद्वाति वातोऽयं सूर्यः तपति यद्भयाद्वर्षते देवो भगणो भाति यद्भयात् यद्वनस्पतयो बीता लताश्चौषधिभिः सह स्वे स्वे काले विगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीता नोत्सर्पति उदधिर्यतः अग्निरिन्धे स गिरिभिः भूर्नमज्जति यद्भयात् नभो ददाति श्वसतां पदं यन्नियमाददः लोकं स्वदेहं तनुते महान् तप्तभिरावृतं गुणाभिमानिनो देवाः सर्गादिश्वस्य यद्भयात् वर्तन्ते अनुयुगं येषां वशये तच्चराचरं सो अनन्तोऽन्तकरः कालो अनादिरादिकृदव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 39 श्रीहरये नमः। श्रीहरये नमः। अथ 30 कपिल उवाच तस्यैतस्य जनो नूनं नायं वेदोरुविक्रमं काल्यमानोऽपि बलिनो वायोरिव घनावलिः यं यम् अर्थम् उपादत्ते दुःखेन सुखहेतवे तं तं दुनोति भगवान् पुमान् शोचति यत्कृते यदध्रुवस्य देहस्य सानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहात् गृहक्षेत्रवसूनि च जन्तुर्वै भवयेतस्मिन् यां यां योनिम् अनुव्रजेत् तस्यां सलभते निर्वृतिं न विरज्यते नरकस्थोऽपि देहं वै न पुमान् त्यक्तुमिच्छति नारक्यां निर्वृतौ सत्यां देवमाया विमोहितः आत्मजाया सुतागार पशुद्रविणबन्धुषु निरूढमूलहृदय आत्मानं बहुमन्यते सन्दह्यमान सर्वाङ्ग येषाम् उद्वहनाधिना करोति अविरतं मूढो दुरितानि दुराशयः आक्षिप्तात्मेन्द्रियः स्त्रीणाम् असतीनां च मायया रहोरचितया लापैः शिशूनां कलभाषिणां गृहेषु कूटधर्मेषु दुःखतन्त्रेषु अतन्द्रितः कुर्वन् दुःखप्रतीकारं सुखवन् मन्यते गृही अर्थैरापादितैर्गुर्व्या हिंसयेतस्ततश्च तान् पुष्णाति येषां पोषेण शेषभुक्त्यात्यधः स्वयम् वार्तायां लुप्यमानायाम् आरब्धायां पुनः पुनः लोभाभिभूतो निस्सत्त्वः परार्थे कुरुते स्पृहाम् कुटुम्बभरणाकल्पो मन्दभाग्यो वृथोद्यमः
श्रिया विहीनः कृपणो ध्यायन् श्वसिति मूढधीः एवं स्वभरणाकल्पम् तत्कलत्रादयस्तथा नाद्रियन्ते यथा पूर्वम् कीनाशा इव गोचरम् तत्रापि अजातनिर्वेदो भ्रियमाणः स्वयं भृतैः जरयोपात्तवैरूप्यो मरणाभिमुखो गृहे आस्तेवमत्योपन्यस्तम् गृहपालैवाहरन् आमयाव्यप्रदीप्ताग्निः अल्पाहारो अल्पचेष्टितः वायुनोत्क्रमतोत्तारः कपसंवृद्धनाडिकः कासश्वासकृतायासः कण्ठे घुरघुरायते शयानः परिशोचद्भिः परिवीतस्वबन्धुभिः वाच्यमानोऽपि न ब्रूते कालपाशवशं गतः एवं कुटुम्बभरणे व्यापृतात्मा जितेन्द्रियः म्रियते रुदतां स्वानाम् उरुवेदनयास्तदीः यमदूतौ तदा प्राप्तौ भीमौ सरभसेक्षणौ स दृष्ट्वा त्रस्तहृदयः शकृन्मूत्रम् विमुञ्चति यातना देह आवृत्य पाशैर्बद्ध्वा गले बलात् नयतो दीर्घमध्वानम् दण्ड्यम् राजभटायता तयोः निर्भिन्नहृदयः तर्जनैर्जातवेपतुः पतिष्वभिः भक्ष्यमाण आर्तोघम् स्वम् अनुस्मरन् क्षुत्रिट्परीतोर्कदवानलानिलैः सन्तप्यमानः पतितप्तवालुके कृच्छ्रेण पृष्ठे कषया च ताडितः चलत्यशक्तोऽपि निराश्रमोदके तत्र तत्र पतन् श्रान्तो मूर्छितः पुनरुत्थितः पतापापीयसानीतः तमसा यमसादनम् योजनानाम् सहस्राणि नवतिम् नवचाद्वनः त्रिभिर्मुहूर्तैः द्वाभ्याम् वा नीतः प्राप्नोति यातनाः आदीपनम् स्वगात्राणाम् वेष्टयित्वोल्मुकादिमिः आत्ममांसादनम् क्वापि स्वकृत्तम् परतोऽपि वा जीवतश्चान्त्राभ्युद्धारः श्वगृद्रैः यमसादने सर्पवृश्चिकदंशाद्यैः दशद्भिः चात्मवैशसम् कृन्तनम् चावयवशो गजादिभ्योऽभिधापनम् पातनम् गिरिशृङ्गेभ्यो रोधनम् चाम्बुगर्तयोः यास्तामिस्रान् दतामिस्राम् रौरवाद्याश्च यातनाः भुङ्क्ते नरो वा नारी वा मितः सङ्गेन निर्मिताः अत्रैव नरकस्वर्ग इति मातः प्रचक्षते या यातना वै नारक्यः ता इहाप्युपलक्षिताः एवम् कुटुम्बम् बिभ्राड उदरम् भर एव वा विसृज्येहो भयम् प्रेत्य भुङ्क्ते तत्फलमीदृशम् एकः प्रपद्यते द्वान्तम् हित्वेदम् स्वकलेवरम् कुशलेतरपाथेयो भूतद्रोहेण यद्भृतम् दैवेनासादितम् तस्य शमलम् निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य हृतवित्त इवातुरः केवलेन ह्यधर्मेण कुटुम्बभरणोत्सुकः याति जीवो अन्धतामिस्रम् चरमम् तमसः पदम् अधस्तात् नरलोकस्य यावतीर्यातनादयः क्रमशः समनुक्रम्य पुनरत्राव्रजेत् शुचिः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 30ोऽध्यायः श्रीहरये नमः। अथैकत्रिंशोऽध्यायः श्रीभगवानुवाच कर्मणा दैवनेत्रेण जन्तुर्देहोपपत्तये त्र्याः प्रविष्ट उदरम् पुंसो रेतः कणाश्रयः कललम् त्वेकरात्रेण पञ्चरात्रेण बुद्बुदम् दशाहेन तु कर्कन्दूः पेष्यण्डम् वा ततः परम् मासेन तु शिरोद्वाभ्याम् बाह्वङ्ग्र्यादि अङ्गविग्रहः न कलो मास्ति चर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः
चतुर्भिः दातवः सप्त पञ्चभिः क्षुत्रुडुद्भवः षड्भिः जरायुणावीतः कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्दान्नपानाद्यैः एतद्धातुरसम्मते शेते विण्मूत्रयोर्गर्ते स जन्तुः जन्तुसम्भवे कृमिभिः क्षतसर्वाङ्गः सौकुमार्यात् प्रतिक्षणम् मूर्छाम् आप्नोति उरुक्लेशः तत्रत्यैः क्षुधितैर्मुहुः कटुतीक्ष्णोष्णलवण रूक्षाम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्बेन संवृतस्तस्मिन् अन्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोधरः अकल्पः स्वाङ्गचेष्टायाम् शकुन्तैव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्मजन्म शतोद्भवम् स्मरन् दीर्घम् अनुश्वासम् शर्म किम् नावविन्दते आरभ्य सप्तमान्मासात् लब्धबोधोऽपि वेपितः नैकत्रास्ते सूतिवातैः विष्टा भूरिव सोदरः नाथमान ऋषिर्भीतः सप्तवद्रिः कृताञ्जलिः स्तुवेदतम् विक्लवया वाचा येनोदरेऽर्पितः जन्तुरुवाच तस्योपसन्नमवितुम् जगदिच्छयात्त नानातनोर्भुवि चलच्चरणारविन्दम् सोऽहम् व्रजामि शरणम् ह्यकुतो भयम् मे येनेदृशी गतिरदर्श्य सतोऽनुरूपा यस्त्वत्र बद्धैव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीम् अवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोधम् आतप्यमान हृदये वसितम् नमामि यः पञ्चभूतरचिते रहितः शरीरेच्छन्नो यतेन्द्रियगुणार्थचिदात्मकोऽहम् तेनाविकुण्ठमहिमानम् ऋषिम् तमेनम् वन्दे परम् प्रकृतिपूरुषयोः पुमांसम् यन्माययोरुगुणकर्म निबन्धनेऽस्मिन् सांसारिके पतिचरन् सदभिश्रमेण नष्टस्मृतिः पुनरयम् प्रवृणीत लोकम् युक्त्या कया महदनुग्रहम् अन्तरेण ज्ञानम् यदेतत् अदधात् कथमः स देवः त्रैकालिकम् स्थिरचरेषु अनुवर्तितांशः तम् जीवकर्म पदवीम् अनुवर्तमानाः तापत्रयोपशमनाय वयम् भजेम देह्यन्यदेहविवरे जठराग्निनाश्रित् विण्मूत्रकूपपतितो वृषतप्तदेहः इच्छन्नितो विवसितुम् गणयन् स्वमासान् निर्वास्यते कृपणधीः भगवन् कदानु येनेदृशीम् गतिमसौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिम् अस्य कुर्यात् पश्यत्ययम् दिशणया ननु सप्तवद्रिः शारीरके दमशरीर्यपरस्वदेहे यत्सृष्टयासम् तमहम् पुरुषम् पुराणम् पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहम् वसन्नपि विभो बहु दुःखवासम् गर्भान्न निर्जिगमिषे बहिरन्धकूपे यत्रोपयातम् उपसर्पति देवमाया मिथ्यामतिर्यदनुसंसृतिचक्रमेतत् तस्मादहम् विगतविक्लव उद्धरिष्य आत्मानमाशु तमसः सुहृदात्मनैव भूयो यथा व्यसनमेतद् अनेकरन्ध्रम् मामे भविष्यत् उपसादित विष्णुपादः कपिल उवाच एवम् कृतमतिर्गर्भे दशमास्यः स्तुवन् ऋषिः सद्यः क्षिपत्यवाचीनम् प्रसूत्यै सूतिमारुतः तेनावसृष्टः सहसा कृत्वा वाक्शिरातुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हतस्मृतिः
पतितो भुव्यसृङ्मूत्रे विष्टा भूरिव चेष्टते रोरूयति गते ज्ञाने विपरीतां गतिं गतः परच्छन्दं न विदुषा पुष्यमाणो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुं मनीश्वरः शायितो अशुचिपर्यङ्के जन्तुः स्वेदजदूषिते नेशः कण्डूयनेऽङ्गानाम् आसनोत्तानचेष्टने तुदन्त्यामत्वचं द्वंशा मशकामत्कुणादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यदा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानात् इद्धमन्युः शुचार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय चात्मनः भूतैः पञ्चभिरारब्धे देहे देह्यबुधो सकृत् अहं ममेति असद्ग्राहः करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिम् यो नु याति ददत्क्लेशम् अविद्या कर्मबन्धनः यदि असद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिः श्रीर्ह्रीर्यशः क्षमा शमोदमो भगश्चेति यत्सङ्गात् याति संशयम् तेषु अशान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्यात् शोच्येषु योषित्क्रीडा मृगेषु च न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित्सङ्गात् यथा पुंसो यथा तत्सङ्गिसङ्गतः प्रजापतिः स्वां दुहितरं दृष्ट्वा तद्रूपधर्षितः रोहिद्भूतां सोन्वधावत् वृक्षरूपी हतत्रपः तत्सृष्टसृष्टसृष्टेषु कोऽन्वखण्डितदीः पुमान् ऋषिं नारायणं ऋते योषिन्मय्येह मायया बलं मे पश्य मायायाः त्रिमय्या जयिनोदिशाम् या करोति पदाक्रान्तान् ब्रूविजृम्भेण केवलम् सङ्गं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निरयद्वारमस्य योपयाति शनैर्माया योषिद्देव विनिर्मिता ताम् ईक्षेतात्मनो मृत्युम् तृणैः कूपमिवावृतम् यां मन्यते पतिं मोहान् मन्मायां वृषभायतीम् स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यगृहप्रदम् तामात्मनो विजानीयात् पत्यपत्यगृहात्मकम् दैवोपसादितं मृत्युम् मृगयोर्गायनं यथा देहेन जीवभूतेन लोकाल्लोकम् अनुव्रजन् भुञ्जान एव कर्माणि करोति अविरतं पुमान् जीवो ह्यस्यानुगो देहो भूतेन्द्रियमनोमयः तन्निरोधोऽस्य मरणम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येक्षा योग्यता यदा तत्पञ्चत्वम् अहं मानात् उत्पत्तिः द्रव्यदर्शनम् यताक्ष्णोः द्रव्यावयव दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टुः द्रष्टृत्वा योग्यतानयोः तस्मान्न कार्यः सन्त्रासो न कार्पण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गः चरेदिह सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया माया विरचिते लोके चरेत् न्यस्य कलेवरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 31 श्रीहरये नमः श्रीहरये नमः श्रीहरये। अथ 32 कपिल उवाच अथ यो गृहमेधीयान् धर्मानेवावसन् गृहे
कामम् अर्थम् च धर्मान् स्वान् दोग्धीभूयः पिपर्तितान् स चापि भगवद्धर्मात् काममूढः पराङ्मुखः यजते क्रतुभिर्देवान् पितृंश्च श्रद्धयान्वितः तच्छ्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकम् सोमपाः पुनरेष्यति यदा चाहीन्द्रशय्यायाम् शेतेऽनन्तासनो हरिः तदा लोकालयम् यान्ति तयेते गृहमेधिनाम् ये स्वधर्मान् न दुह्यन्ति धीराः कामार्थहेतवे निस्सङ्गात् न्यस्तकर्माणः प्रशान्ताः शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ते यान्ति पुरुषम् विश्वतोमुखम् परावरेशम् प्रकृतिम् अस्योत्पत्त्यन्तभावनम् द्विपरार्धावसाने यः प्रलयो ब्रह्मणस्तु ते तावद् अध्यासते लोकम् परस्य परचिन्तकाः क्ष्माम्भोनलानिलवियन्मनैन्द्रियार्थ भूतादिभिः परिवृतम् प्रतिसञ्जिहीर्षुः अव्याकृतम् विशति यर्हि गुणत्रयात्मा कालम् पराख्यम् अनुभूय परस्वयम्भूः एवम् परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतम् पुरुषम् पुराणम् ब्रह्मप्रधानम् उपयान्ति अगताभिमानाः अथ तम् सर्वभूतानाम् हृत्पद्मेषु कृतालयम् श्रुतानुभावम् शरणम् प्रजभावेन भामिनी आद्यस्थिरचराणाम् यो वेदगर्भः सहर्षिभिः योगेश्वरैः कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः वेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणम् ब्रह्म पुरुषम् पुरुषर्षभम् स संसृत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वम् प्रजायते ऐश्वर्यम् पारमेष्ट्यम् च तेऽपि धर्मविनिर्मितम् निषेव्य पुनरायान्ति गुणव्यतिकरे सति ये त्विहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्ति अप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः रजसा कुण्ठमनसः कामात्मानो अजितेन्द्रियाः पितॄन् यजन्त्यनुदिनम् गृहेषु अभिरताशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायाम् कथनीयोरुविक्रमस्य मधुद्विषः नूनम् दैवेन विहता ये चाच्युत कथासुधाम् हित्वा शृण्वन्ति असद्गाताः पुरीशमिव विड्भुजः दक्षिणेन पथार्यम्णः पितृलोकम् व्रजन्ति ते प्रजाम् अनुप्रजायन्ते श्मशानान्तक्रियाकृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमम् सति पतन्ति विवशा देवैः सद्यो विभ्रंशितोदयाः तस्मात् त्वम् सर्वभावेन भजस्व परमेष्टिनम् तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजम् वासुदेवे भगवते भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यम् ज्ञानम् यद्ब्रह्मदर्शनम् यदास्य चित्तम् अर्थेषु समेषु इन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यम् प्रियम् अप्रियमित्युत स तदैवात्मनात्मानम् निस्सङ्गम् समदर्शनम् हेयोपादेयरहितम् आरूढम् पदमीक्षते ज्ञानमात्रम् परम् ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैः भगवान् एकैयते एतावानेव योगेन समग्रेणेह योगिनः युज्यते अभिमतो ह्यर्थो यदसङ्गस्तु कृत्स्नशः ज्ञानमेकम् पराचीनैः इन्द्रियैर्ब्रह्म निर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणाम् यथा महानहम् रूपः
त्रिवृत्पञ्चविधस्वराट् एकादशविधस्तस्य वपुरण्डं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गो विरक्त्या परिपश्यति इत्येतत् कथितं गुर्वी ज्ञानं तद्ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्तो भगवच्छब्दलक्षणः यतेन्द्रियैः पृथग्द्वारैः अर्थो बहुगुणाश्रयः एको नानेयते तद्वत् भगवान् शास्त्रवर्त्मभिः क्रियया क्रतुभिर्दानैः तपस्वाध्यायमर्शनैः आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणाम् योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेण उभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च हीयते भगवानेभिः सगुणो निर्गुणः स्वदृक् प्रावोचम् भक्तियोगस्य स्वरूपं ते चतुर्विधम् कालस्य चाव्यक्तगतेः योऽन्तर्धावति जन्तुषु जीवस्य संसृतिर्बह्वीः अविद्याकर्मनिर्मिताः यास्वङ्गप्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदिशेत् नाविनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदिशेत् न गृहारूढचेतसे नाभक्ताय च मे जातो न मद्भक्तद्विषामपि श्रद्ददानाय भक्ताय विनीताय अनसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय दीयताम् निर्मत्सराय शुचये यस्याहम् प्रेयसाम् प्रियः य इदम् शृणुयादम्ब श्रद्धया पुरुषः सकृत् यो वाभिदत्ते मच्चित्तः सह्येति पदवीम् च मे इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 32 श्रीहरये नमः। श्रीहरये नमः। श्रीहरये। अथ 33 मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री सा कर्दमस्य दयिता किल देवहूतिः विस्रस्तमोहपटला तमभिप्रणम्य तुष्टावतत्त्वविषयाङ्कितसिद्धिभूमिम् देवहूतिरुवाच अताप्यजोऽन्तः सलिलेशयानम् भूतेन्द्रियार्तात्ममयम् वपुस्ते गुणप्रवाहम् सदशेषबीजम् दद्यौ स्वयम् यज्जठराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीहो अवितताभिसन्धिः आत्मेश्वरो अतर्क्य सहस्रशक्तिः सत्त्वम् वृतो मे जठरेण नाताम् कथम् नु यस्योदर एतदासीत् विश्वम् युगान्ते वटपत्र एकः शेते स्म माया शिशुरङ्घ्रिपानः त्वम् देहतन्त्रः प्रशमाय पाप्मनाम् निदेशबाजाम् च विभो विभूतये यतावतारास्तव सूकरादयः तथायमप्यात्मपतोपलब्धये यन्नामधेयश्रवणानुकीर्तनात् यत्प्रह्वणात् यत्स्मरणादपि क्वचित् श्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नुदर्शनात् अहो बतश्वपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यम् ते पुस्तपस्ते जुहुवुः सस्नुरार्याम् ब्रह्मानूचुर्नाम गृह्णन्ति ये ते
तं त्वामहं ब्रह्म परं पुमांसं प्रत्यक्स्रोतस्यात्मनि संविभाव्यं स्वतेजसा ध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भं। मैत्रेय उवाच ईडितो भगवानेवं कपिलाख्यः परः पुमान् वाचा विक्लवयेत्याह मातरं मातृवत्सलः। कपिल उवाच मार्गेणानेन मातस्ते सुसेव्येनोदितेन मे आस्तितेन परां काष्ठाम् अचिरादवरोत्स्यसि। श्रद्धत्स्वैतन्मतं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभवं याया मृत्युं मृच्छन्त्यतद्विदः। मैत्रेय उवाच इति प्रदर्श्य भगवान् सतीं ताम् आत्मनो गतिं स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमतो ययौ। सा चापि तनयोक्तेन योगादेशेन योगयुक् तस्मिन् आश्रमापीडे सरस्वत्याः समाहिताम् अभीक्ष्णावगाह कपिशान् जटिलान् कुटिलालकान् आत्मानं चोग्रतपसा बिभ्रती चीरिणं कृशम्। प्रजापते कर्दमस्य तपोयोगविजृम्भितं स्वगार्हस्थ्यम् अनौपम्यं प्रार्थ्यं वैमानिकैरपि पयःपेन निभाश्यय्या दान्ता रुक्मपरिच्छदाः आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वच्छस्फटिककुड्येषु महामारकतेषु च रत्नप्रदीपा भान्ति ललना रत्नसंयुताः। गृहोद्यानं कुसुमितै रम्यं बह्वमरद्रुमैः कूजद्विहङ्गमिथुनं गायन् मत्तमधुव्रतम्। यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्याम् उत्पलगन्धिन्यां कर्दमेनोपलालितम् हित्वा तदीप्सिततमम् अप्याकण्डलयोषिताम् किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरा वनं प्रव्रजिते पत्यौ अपत्यविरहातुरा ज्ञाततत्त्वापि अभून्नष्टे वत्से गौरिव वत्सला तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहा तादृशे गृहे ध्यायति भगवद्रूपं यदाह ध्यानगोचरम् सुतः प्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येण बलीयसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानम् आत्मना विश्वतोमुखम् स्वानुभूत्या तिरोभूत मायागुणविशेषणम् ब्रह्मणि अवस्थितमतिः भगवत्यात्मसंश्रये निवृत्तजीवापत्तित्वात् क्षीणक्लेशाप्तनिर्वृतिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः तद्देहः परतः पोषोऽपि अकृशश्चाध्यसम्भवात् बभौ मलैरवच्छन्नः सधूमैव पावकः स्वाङ्गं तपोयोगमयं मुक्तकेशं गताम्बरं दैवगुप्तं न बुबुधे वासुदेव प्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरतः परम् आत्मानं ब्रह्मनिर्वाणं भगवन्तम् अवापः तद्वीरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धिम् उपेयुषी तस्याः तद्योगविधुतमार्त्यं मर्त्यमभूत्सरित् स्रोतसां प्रवरा सौम्य
सिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मातरं समनुज्ञाप्य प्रागुदीचीं दिशं ययौ सिद्धचारणगन्धर्वैः मुनिभिः चाप्सरोगणैः सूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समास्ताय साङ्ख्याचार्यैरभिष्टुतः त्रयाणामपि लोकानाम् उपशान्त्यै समाहितः एतन्निगदितं तात यत्पृष्टोऽहं तवानग कपिलस्य च संवादो देवहूत्याश्च पावनः य इदमनुशृणोति योऽपि दत्ते कपिलमुनेः मतम् आत्मयोगगुह्यम् भगवती कृतदीः सुपर्णकेतौ उपलभते भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिक्याम् 18 पारमहंस्याम् संहितायाम् तृतीयस्कन्धे 33 श्रीहरये नमः। श्रीहरये नमः।